श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच, एवं सततयुक्ताय भक्तास्त्वां पर्युपासते, एचाप्यक्षरमव्यक्तं तेषाङ्के योगवित्तमः। श्रीभगवानुवाच, मय्यावेश्यमनो ये मान् नित्ययुक्ता उपासते, श्रद्धया परयोपेतास्ते मे युक्ततमामतः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते, सर्वत्र गमचिन्त्यं च कुटस्थमचलं ध्रुवं, सन्नियमेन्द्रिये ग्रामं सर्वत्र समबुद्धयः, ते प्राप्नुवन्ति मामेव सर्वभूतहितेरतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सप्तचेतसाम्, अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः, अनन्येनैव योगेन मां ध्यायन्त उपासते, तेषामहं समुद्धर्ता मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ मय्यावेशितचेतसा, मय्येव मन आधस्त्व मयि बुद्धिन निवेशय, निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्, अभ्यासयोगेन ततो मामिञ्चाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव, मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथेतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिता, सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते, ध्यानात् कर्मफलत्यागस्त्यागच्छन्ति निरन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च, निर्ममो निरहङ्कारः समदुःखः सुखक्षमी, सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यार्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः, यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगैर्मुक्तेय स च मे प्रियः, अनपेक्ष च शुचिर्दक्ष उदासीनो गतव्यथा। सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः, यो न वृष्यति न द्वेष्टि न शोचति न काङ्क्षति। शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः, समक्षत्रो च मित्रे च तथा मानापमानयोः, शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः। तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित्, अनिकेतस स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते, श्रद्धधानामत्परमा भक्तास्तेतीव मे प्रियः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।